अथ द्वितीयोध्याय भगवान का गर्भ प्रवेश और देवताओं द्वारा गर्भस्तुति। श्री शुक उवाच प्रलंब बकचारुण तृणावर्त महासन ही मुष्टिकारिष्ट द्विद पूतना केसी धेनु कही अन्यश्चासुरभूपालैर्बाण भौमादिभिर्युतः जदूनाम कदनम चक्रे बली मागध संश्रयः ते पीडिता निबिबिसुः कुरु पांचाल केकयान् शाल्वान् विदर्भान् निषधान् विदेहान् कोशलानपि एके तमलरुन्धाना ज्ञातयः पर्युपासते हतेषु षट्सु बालेषु देवक्या औग्रसेनिना सप्तमो वैष्णवम् धाम यमनन्तम् प्रचक्षते गर्भो बभूव देवक्या हर्ष शोक विवर्धनः। भगवानपि विश्वात्मा विदित्वा कंसजम् भयम् जदूनाम् निजनाथानाम् योगमायाम् समादिशात् गच्छ देवी ब्रजम् भद्रे गोप गोभिरलम् कृतम् रोहिणी वसुदेवस्य भार्यास्ते नन्द गोकुले अन्याश्च कंस संविघ्ना विवरेषु वसन्ति। देवक्या जठरे गर्भम् शशाख्यम् धाम मामकम् तत्सन्निकृष्य रोहिण्या उदरे संनिवेशय अथाहमंस भागेन देवक्यः पुत्रताम् शुभे प्राप्स्यामि त्वम् यशोदायाम् नन्दपत्न्याम् भविष्यसि। अर्चिष्यन्ति मनुष्यास्त्वाम् सर्वकामबलेश्वरीम् धूपोपहारबलभिः सर्वकामबलप्रदाम् नामधेयानि कुर्वन्ति स्थानानि च नरा भुवि दुर्गेति भद्रकालीति विजया वैष्णवीति च कुमुदा चण्डिका कृष्ण माधवी कन्यकेति च माया नारायणीशानि शारदेत्यम्बिकेति च। गर्भसंकर्षणात्तं वै प्राहुः संकर्षणम् भुवि रामेति लोकरमणात् बलम् बलवदुच्छयात् सन्देष्टैवम् भगवता तथेत्योमिति तद्वचः प्रतिगृह्य परिक्रम्य गाम गता तत्तथा करोत्। गर्भे प्रणीते देवक्या रोहिणीम् योग निद्रया अहो विशंसितो गर्भ इति पौरा विचुक्रशुः। भगवानपि विश्वात्मा भक्तानाम भयंकरः आविवेशांश भागेन मन आनक दुन्दुभेः स बिभ्रत् पौरुषम् धाम भ्राजमानो जथा रविः दुरासदोति दुर्धर्षो भूतानाम् सम्बभूवः। ततो जगन्मङ्गलमच्युतांशम् समाहितम् शूरसुतेन देवी दधार सर्वात्मकमात्मभूतम् काष्ठा जथानन्दकरम् मनस्तः सा देवकी सर्वजगन्निवास निवास भूता नितराम् नरेजे भोजेन्द्रगेहेऽग्निशिखे वरुद्धा सरस्वती ज्ञान खले जथा सती ताम् वीक्ष्य कंसः प्रभया जितान्तराम् विरोचयन्तीम् भवनम् शुचिस्मिताम् आहैष मे प्राणहरो हरिर्गुहाम् ध्रुवम् श्रितो यन्न पुरे यमिद्धषि किमद्य तस्मिन् करणीयमाशु मे जदर्थ तन्त्रो न विहन्ति विक्रमम् स्त्रियः श्वशुर्गुरुमत्या बधोयम् यशः श्रियम् हन्तनुकालमायुः। स एष जीवन् खलु सम्परेतो वर्तेत योऽत्यन्तनिशंसितेन देहे मृते तम् मनुजः शपन्ति गन्ता तमन्धम् तनुमानिनो ध्रुवम् इति घोरतमाद्भावात् सन्निवृत्तः स्वयम् प्रभु आस्ते प्रतीक्षंस्तज्जन्म हरिर्वैरानुबन्धकृत् आसीनः संविसंस्तिष्ठन् भुञ्जानः पर्यटन्महिम् चिन्तयान हृषिकेशमपश्यत् तन्मयम् जगत् ब्रह्मा भवश्च तत्रैत्य मुनिभिर्नारदादिभिः देवैः सानुचरैः साकम् गिर्भिर्भीषणमैडयन् सत्यव्रतम् सत्यपरम् त्रिसत्यम् सत्यस्य योनिम् निहितम् च सत्ये सत्यस्य सत्यम् ऋतसत्यनेत्रम् सत्यात्मकम् त्वाम् शरणम् प्रपन्नः।
एकायनसौ द्विफलस्त्रिमूलश्चतुरसः पञ्चविध षडात्मा सप्तत्वगष्टवितपो नवाक्षो दश छदिदिखगो ह्यादिवृक्षः त्वमेक एवास्य सतः प्रसूतिस् त्वं सन्निधानं त्वमनुग्रहश्च त्वन्मायया संवृतचेतसस्त्वाम् पश्यन्ति नानान विपश्चितो ये बिभर्षि रूपाण्यवबोधयात्मा क्षेमाय लोकस्य चराचरस्य सत्तोपपन्नानि सुखावहानि सताम भद्राणि मुहुखलानाम् वयम्बुजाक्षाखिल सत्त्वधाम्नि समाधिनावेशित चेतसैके त्वत्पादपोतेन महत्कृतेन कुर्वन्ति गोवत्सपदम् भवाब्धिम् स्वयं समुत्तीर्ज सुदुस्तरं द्युमन् भवार्णवम् भीममदभ्रसौहृदः भवत्पदाम्भोरुहनावमत्र ते निधाय जातः सदनुग्रहो भवान् यन्नीरविन्दाक्ष विमुक्तमानिनः त्वय्यस्तभावादविशुद्धबुद्धयः आरुह्य कृष्णेण परम् पदम् ततः पत्यन्तधो नादृतजुष्मदङ्घ्रयः तथा न ते माधवतावकः क्वचित् भ्रश्यन्ति मार्गा त्वयि बद्धसहृदः त्वयाभिगुप्ता विचरन्ति निर्भया विनायकानि कपमूर्धसु प्रभो सत्त्वम् विशुद्धम् श्रयते भवान् स्थितौ शरीरिणाम् श्रेयोपायनम् वपुः वेदक्रियायोगतपः समाधिभिः तवार्हणम् येन जनः समीहते सत्त्वम् न चेद्धातरिदम् निजम् भवेत् विज्ञानमज्ञानभिदापमार्जनम् गुणप्रकाशैरनुमीयते भवान् प्रकाशतेजस्य च येन वा गुणः नानामरूपे गुणजन्मकर्मभिर्निरूपितव्ये तव तस्य साक्षिणः मनोवचोभ्यामनुमेयवर्त्मनो देवक्रियायाम् प्रतियन्त्यथापि शृणवन् गृणन् संस्मरयंश्च चिन्तयन् नामानि रूपाणि च मङ्गलानि ते क्रियासु यस्त्वच्चरणारविन्दय राविष्टचेता न भवाय कल्पते दिष्ट्या हरिष्या भवतः पदो भुवो भारोपनीतस्तव जन्म नेषितुः दिष्ट्याङ्किताम् त्वत्पदकैषु शोभनैः द्रक्ष्याम् गाम्द्याम् च तवानुकम्पिताम् न ते भवस्येष भवस्य कारणम् विना विनोदम् बत तर्कयामहे भवो निरोध स्थितिरप्य विद्यया कृता जतस्त्वय्यभयाश्रयात्मनि मत्स्यास्वकच्छप नृसिंहवराहंस राजन्य विप्रविबुधे सुकृतावतारः त्वम् पाशि नस्त्रिभुवनम् च यथाधुनेश भारम् भुवो हरजदुत्तम बन्दनम् ते दिष्ट्याम्ब ते कुक्षिगतः परः पुमान् हंसेन साक्षात् भगवान् भवायनः मा भूद्भयम् भोजपतेर्मुमूर्षोर् गुप्ता यदूनाम् भविता तवात्मजः श्रीशुक उवाच इत्यभीष्टूय पुरुषम् जद्रूपमनिदम् यथा ब्रह्मेशानौ पुरोधाय देवः प्रतिययुर्दिवम् इति श्रीमद्भागवते महापुराणे परमहंस्यां संहितायाम् दशमस्कन्धे पूर्वार्धे गर्भगत विष्णोर्ब्रह्मादिकृतस्तुतिर्नाम द्वितीयोऽध्याय।